विश्वामानुषक प्रियन्ते नाम सहरे गृणीमसि विद्मादमुत्संयता बभूथा आभूत्या सहजा वज्रदायक सह बिभर्ष्य विभूत उत्तरम् कर्त्वा नो मन्यासह मे येधि महाधनस्य पुरोहूत संसृजे संसृष्टं धनामुभयम् समाग्रतमस्मभ्यं दत्ता वरुणश्च मन्योः भियं दधा हृदये क्षत्रावपराजिता अपनिलायन्ता धन्वानागा धन्वाना जिञ्जाये मधन्वाना तीव्रा समदो जये मा धनुशत्रारपकामङ्गृणाति धन्वाना सर्वा प्रदिशो जये मा शान्ता पृथिवी शिवमन्तरिक्षं योर्ना देव्यभायन्ना अस्तु शिवादिश प्रदिश उत्तिश न आपो विश्वतः परिपान्त सर्वतः शान्तिः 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 भद्रं कर्णेभिः कर्णेभिः भद्रं भद्रं कर्णेभिः शृणुयाम शृणुयाम कर्णेभिः भद्रं भद्रं कर्णेभिः शृणुयाम कर्णेभिः शृणुयाम शृणुयाम कर्णेभिः कर्णेभिः शृणुयाम देवा देवा शृणुयाम कर्णेभिः कर्णेभिः शृणुयाम देवाः शृणुयाम देवा देवा शृणुयाम शृणुयाम देवा भद्रं भद्रं देवा शृणुयाम शृणुयाम देवा भद्रं देवा भद्रं भद्रं देवा देवा भद्रं पश्येम पश्येम भद्रं देवा देवा भद्रं पश्येम भद्रं पश्येम पश्येम भद्रं भद्रं पश्येमाक्षभिरक्षभिः पश्येम भद्रं भद्रं पश्येमाक्षभिः पश्येमाक्षभिरक्षभिः पश्येम पश्येमाक्षभिर्यजत्रा यजत्रा अक्षभिः पश्येम पश्येमाक्षभिर्यजत्राः अक्षभिर्यजत्रा यजत्रा अक्षभिरक्षभिर्यजत्राः अक्षभिरित्यक्षाभिः यजत्रा इति यजत्राः स्थिरैरङ्गैरङ्गैः स्थिरैस्थिरैरङ्गैः स्तुष्टुवांसस्तुष्टुवांसोऽङ्गैः स्थिरैस्थिरैरङ्गैः स्तुष्टुवांसाः अङ्गैस्तुष्टुवांसस्तुस्तुवांसोऽङ्गैरङ्गैस्तुष्टुवांसस्तनोभिस्तनोभिस्तुस्तुवांसोऽङ्गैरङ्गैस्तुष्टुवांसस्तनोभिः तुष्टुवांसस्तनोभिस्तनोभिस्तुस्तुवांसस्तुष्टुवांसस्तनोभिर्विविधनोभिस्तुस्तुवांसस्तुष्टुवांसस्तनोभिर्वी तुस्तुवांस इति तुस्तुवांसः तनोभिर्विविधनोभिस्तनोभिर्व्याशेमाशेमविधनोभिस्तनोभिर्व्याशेम व्याशेमाशेमविव्याशेम देवहीतं देवहीतमशेमविव्याशेम देवहीतम् अशेम देवहीतं देवहीतमशेमाशेम देवहीतं यद्यद्देवहीतमशेमाशेम देवहीतं यत् देवहीतं यद्यद्देवहीतं देवहीतं यदायुरायुर्यद्देवहीतं देवहीतं यदायोः देवहीतमिति देवाहीतम्
यदायुरायुर्यद्यदायो आयुरित्यायो फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराज भगवान् प्रादुराशीन्महामुने श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।
ಮೋ